तत्सेवोत्कर्षोभरीर्नाम पूर्वं कालिद्यन्ताद्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोलेतार्क्ष्यं साक्षाद्वैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं वीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्वेलदर्पात् सर्पाराते कल्पितं भागमश्नन् तेन क्रोधात् तत्पदाम्भोजभाज पक्षक्षिप्तस्तद्दुरापं सयोगात् घोरे तस्मिन् सूरजानीरवासे तीरे वृक्षा वीक्षताक्ष्वेलवेगान् पक्षिव्रातापेतुरभ्रे पतन्तः कारुण्याद्यं त्वन्मनस्तेन जातम् काले तस्मिन् एकदासीरपाणिं मुक्त्वा याते यामुनं काननान्तं त्वय्युद्धामग्रीष्मभीष्मोष्मतप्ता गोपालव्यापिबन् क्वेलतोऽयम् नश्यज्जीवान् विच्युतान् क्षात्मलेतान् विश्वान् पश्यन्नच्युतं तं द्रयाद्रः प्राप्योपान्तं जीवयामासि तद्राक्पीयूषाम्भोवर्षिभिः श्रीकटाक्षैः किं जातो हर्षवर्षातिरेकः सर्वाङ्गेष्वित्युत्थिताकोपसङ्गाः दृष्ट्याग्रे त्वां तत्कृतं सद्वितं स्वामालिङ्गं दृष्टनानाप्रभावाः गावश्चैवं लब्धजीवाक्षणेन स्फीतानन्दा स्वां च दृष्ट्वा पुरस्तात् द्रागाववुः सर्वतो हर्षबाष्पं व्यामुञ्चन्त्यो मन्दमुज्जन्निनादाः रोमाञ्चोऽयं सर्वतो नः शरीरे भूयस्यन्तः काचिदानन्दमूर्छा आश्चर्योऽयं क्वेलवेगो मुकुन्दे चुक्तो गोपैर्नन्दितो वन्दितो भूः एवं भक्तान् मुक्तजीवानपि त्वं मुग्धापाङ्गैरस्तरोगां सनोषि ताद्भूतस्फीतकारुण्यभूमा रोगात्पाया वायुगेहादिनाथा भूमा रोगात्पाया वायुगेहादिनाथा रोगात्पाया वायुगेहादिनाथा तत्सेवोत्कर्षोभरीर्नाम पूर्वं कालिद्यन्ताद्वादशाब्दं तपस्यन् मीनव्राते स्नेहवान् भोगलोलेतार्क्ष्यं साक्षाद्वैक्षताग्रे कदाचित् त्वद्वाहं तं सक्षुदं तृक्षसूनुं वीनं कञ्चिज्जक्षतं लक्षयन् सः तप्तश्चित्ते शप्तवानत्र चेत्त्वं जन्तून् भोक्ता जीवितं चापि मोक्ता तस्मिन् काले कालियः क्वेलदर्पात् सर्पाराते